स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्त्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजाम्। महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्त्विदिदमम्बुजं समजनीति चिन्तामगात्। अमुष्य हि सरोरुहः किमपि कारणं सम्भवे दिति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान्। ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरन् किमपि नैव सन्दृष्टवान्। निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही। शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः। अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम्। किरीटमुकुटोल्लसत्कटकहारकेयूरयुङ् मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलायकुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम्। श्रुतिप्रकरदर्शितप्रचुरवैभवश्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्टधियमाशु मे भुवननिर्मितौ कर्मठा मितिद्रुहिणवर्णितस्वगुणबृंहिमा पाहि माम्। लभस्व भुवनत्रयी रचनदक्षतामक्षतां गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति युदीर्य गिरमादधा मुदितचेतसं वेधसम्। शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलन्मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपाथसि पीतवान्। तवैव कृपया पुनः सरसिजेन तेनैव स प्रकल्प्य भुवत्रयीं प्रववृते प्रजानिर्मितौ। तथाविधकृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते।